कल्याणमन्दिरमुदारमवद्यभेदे भीताभयप्रदमनिन्दितमङ्घ्रिपद्मम् संसारसागरनिमज्जदशेषजन्तो पोतायमानमभिनम्य जिनेश्वरस्य यस्य स्वयं सुरगुरुर्गरिमाम्बुराशेः स्तोत्रं सुविस्तृतमतिर्न विभुर्विधातुम् तीर्थेश्वरस्य कमठस्मय धूमकेतो तस्याहमेष किल संस्तवनं करिष्ये सामान्यतोऽपि तव वर्णयितुं स्वरूपा मस्मादृशाः कथमधीश भवन्त्यधीशा दृष्टोऽपि कौशिकशिशुर्यदि वा दिवान्धो रूपं प्ररूपयति किं किल घर्मरश्मि मोहक्षयादनुभवन्नपि नाथमर्त्यो नूनं गुणान् गणयितुं न तव क्षमेत कल्पान्तवान्तपयसः प्रकटोऽपि यस्मात् मीयेत केन जलधिर्ननुरत्नराशिः अभ्युद्यतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्यगुणाकरस्य बालोऽपि किं न निजबाहुयुगं वितत्या विस्तीर्णतां कथयति स्वधियाम्बुराशेः ये योगिनामपि न यान्ति गुणास्तवेषा वक्तुं कथं भवति तेषु ममावकाशः जाता तदेवमसमीक्षितकारितेयं जल्पन्ति वानि जगिराननुपक्षिणोऽपि आस्तामचिन्त्य महिमाजिन संस्तवस्ते नामापि पाति भवतो भवतो जगन्ति तीव्रातपोपहत पान्थजनानि दाघे प्रीणाति पद्मसरसः सरसोऽनिलोऽपि हृद्वर्तिनि त्वयि विभो शिथिली भवन्ति जन्तोः क्षणेन निबिडापि कर्मबन्धाः सद्यो भुजङ्गममया इव मध्यभागा मभ्यागते वनशिखण्डिनि चन्दनस्य मुच्यन्त एव मनुजा सहसा जिनेन्द्रा रौद्रैरुपद्रवशतैस्त्वयि वीक्षितेऽपि गोस्वामिनि स्फुरित तेजसि दृष्टमात्रे चोरैरिवाशु पशवः प्रपलायमानैः त्वं तारको जिन कथं भविनां तयेव त्वामुद्वहन्ति हृदयेन यदुत्तरन्तः यद्वा धृतिस्तरसि यच्चलमेष नूना मन्तर्गतस्य मरुतः स किलानुभावः यस्मिन्हर प्रभृतयोऽपि हता प्रभावाः सोऽपि त्वया रतिपतिः क्षपितः क्षणेन विद्यापिताहुतभुजः पयसाथ येन पीतं न किं तदपि दुर्धरवाडवेन स्वामिन्न नल्पगरिमाणमपि प्रपन्ना स्वां जन्तवः कथमहो हृदये दधानाः जन्मोदधिं लघुतरन्त्यति लाघवेन चिन्त्यो न हन्त महतां यदि वा प्रभावः क्रोधस्त्वया यदि विभो प्रथमं निरस्तो ध्वस्तास्तदा वद कथं किल कर्मचौराः प्लोषत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि त्वां योगिनो जिन सदा परमात्मरूपा मन्वेषयन्ति हृदयाम्बुजकोशदेशे पूतस्य निर्मलरुचिर्यदि वा किमन्या दक्षस्य सम्भवपदं ननु कर्णिकायाः ध्यानाजिनेश भवतो भविनः क्षणेन देहं विहाय परमात्मदशां व्रजन्ति तीव्रानलादुपलभावमपास्य लोके चामीकरत्वमचिरादिवधातु भेदाः अन्तः सदैव जिनयस्य विभाव्यसे त्वं भव्यैः कथं तदपि नाशयसे शरीरम् एतस्त्वरूपमथ मध्य विवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावाः आत्मा मनीषिभिरयं त्वदभेदबुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभावः पानीयमप्यमृतमित्यनुचिन्त्यमानं किं नामनो विषविकारमपाकरोति त्वामेव वीततमसं परवादिनोऽपि नूनं विभो हरिहराधिधिया प्रपन्नाः किं काचकामलिभिरीशसितोऽपि शङ्खो नो गृह्यते विविधवर्णविपर्ययेण
धर्मोपदेशसमये सविधानुभावा दास्तां जनो भवति ते तरुरप्यशोकः अभ्युद्गते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोकः चित्रं विभो कथमवाग्मुखव्रन्तमेव विश्वक्पतत्य विरलासुरपुष्पवृष्टिः त्वद्गोचरे सुमनसां यदि वा मुनीषा गच्छन्ति नूनमथ एव हि बन्धनानि स्थाने गभीरहृदयोदधि सम्भवायाः पीयूषतां तव गिरः समुदीरयन्ति पीत्वा यतः परमसम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्यजरामरत्वम् स्वामिन् सुदूरमवनम्य समुत्पतं तो मन्ये वदन्ति शुचयः सुरचामरौघः यस्मै नतिं विदधते मुनिपुङ्गवाय ते नूनमूर्ध्वगतयः खलु शुद्धभावाः श्यामं गभीरगिरमुज्ज्वलहेमरत्ना सिंहासनस्थमिह भव्यशिखण्डिनस्त्वाम् आलोकयन्तिरभसेन नदन्तमुच्छैश्चामीकराद्रिशिरसीव नवाम्बुवाहम् उद्गच्छता तव क्षितिद्युतिमण्डलेन लुप्तच्छदच्छ विरशोकतरुब्रभूव सान्निध्यतोऽपि यदि वा तव वीतरागा नीरागतां व्रजति को न सचेतनोऽपि भो भोः प्रमादमवधूय भजध्वमेन मागत्य निर्वृतिपुरीं प्रति सार्थवाहम् एतन्निवेदयति देव जगत्त्रयाय मन्येन दन्नभिनवः सुरदुन्दुभिस्ते उद्योतितेषु भवता भुवनेषु नाथा तारान्वितो विधुरयं विहताधिकारः मुक्ता कलापकलितोल्लसितातपत्रा व्याजा त्रिधाधृततनुध्रुवमभ्युपेतः स्वेन प्रपूरितजगत्त्रयपिण्डितेन कान्तिप्रतापयशसामिव सञ्चयेन माणिक्यहेमरजतप्रविनिर्मितेन सालत्रयेण भगवन्नभितो विभासि दिव्यस्रजोजिननमत्रिदशाधिपाना मृस्तुज्यरत्नरचितानपि मौलिबन्धान् पादौ शयन्ति भवतो यदि वा परत्र त्वत्सङ्गमे सुमनसो न रमन्त एव त्वं नाथ जन्म जलधेर्विपराग्मुकोऽपि यत्तारयस्य सुमतो निजपुष्ठलग्नान् युक्तं हि पार्थिवनिपस्य समस्तवैव चित्रं विभो यदसि कर्म विपाकशून्यः विश्वेश्वरोऽपि जनपालकदुर्गतस्त्वम् किं वाक्षरप्रकृतिरप्यलिपेस्त्वमीश अज्ञानमद्यपि सदैव कथं चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतुः प्राग्भारसंवृतनभांसि रजांसि रोषाः दुःस्थापितानि कमठेन शठेन यानि छायापि तैस्तवननाथ हताः ताशो ग्रस्तस्त्वमीभिरयमेव परं दुरात्मा यद्गर्जदूर्जितघनौघमदभ्रभीमा भ्रश्यत्तडिन्मुसलमांसलघोरधारम् दैत्येन मुक्तमथ दुस्तरवारि दध्रे तेनैव तस्य जिनदुस्तरवारि कृत्यम् ध्वस्तोर्ध्वकेशविकृताकृतिमर्त्यमुण्डा प्रालम्बभृद्वयदवक्त्रविनिर्यदग्निः प्रेतव्रजः प्रतिभवन्तमपीडितो यः सोऽस्याभवत् प्रतिभवं भवदुःखहेतुः धन्यास्त एव भुवनाधिपये त्रिसन्ध्या माराधयन्ति विधिवद्विदुतान्यकृत्याः भक्त्योल्लसत्पुलकपक्ष्मलदेहदेशाः पादद्वयं तव विभो भुवि जन्मभाजः अस्मिन्न पारभववारिनिधौ मुनीषा मन्येन मे श्रवणगोचरतां गतोऽसि आकर्णिते तु तव गोत्रपवित्रमन्त्रे किं वा विपद्विषधरी सविधं समेति जन्मान्तरेऽपि तव पादयुगं न देवा मन्ये मया महितमीहि तदा न दक्षम् तेनेह जन्मनि मुनीश पराभवानां जातो निकेतनमहं मथिताशयानां नूनं न मोहतिमिरावृतलोचनेन
पूर्वं विभो सकृदपि प्रविलोकितोऽसि मर्माविधो विधुरयन्ति हि मामनर्थाः प्रोद्यत्प्रबन्धगतयः कथमन्यथैते आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या जातोऽस्मि तेन जनबान्धव दुःखपात्रम् यस्मात् क्रियाः प्रतिफलन्ति न भावशून्याः त्वं नाथ दुःखि जनवत्सल हे शरण्या कारुण्यपुण्यवसते वशिनां वरेण्य भक्त्यानते मयि महेश दयां विधाय दुःखाङ्कुरोद्धलन तत्परतां विधेहि निःसङ्ख्यसार शरणं शरणं शरण्या मासाद्य साधितरिपुप्रथितावदातम् त्वत्पादपङ्कजमपि प्रणिधानवन्द्यो वन्द्योऽस्मि तद्भुवनपावनः हतोऽस्मि देवेन्द्रवन्द्यविदिताखिलवस्तुसारा संसारतारकविभो भुवनाधिनाथ त्रायस्वदेव करुणाहृदमां पुनीः सीदन्तमद्य भयदव्यसनाम्बुराशेः यद्यस्ति नाथ भवदङ्घ्रिसरोरुहाणाम् भक्तेः फलं किमपि सन्ततसञ्चितायाः तन्मे त्वदेकशरणस्य शरण्य भूयाः स्वामित्वमेव भुवनेत्र भवान्तरेऽपि इत्थं समाहितधियो विधिवज्जिनेन्द्रा सान्द्रोल्लसत्पुलककं चुकिताङ्गभागाः त्वद्बिम्बनिर्मलमुखाम्बुजबद्धलक्ष्या ये संस्तवं तव विभो रचयन्ति भव्याः जननयनकुमुदचन्द्रप्रभास्वराः स्वर्गसम्पदो भुक्त्वा ते विगलितमलनिचया अचिरान्मोक्षं प्रपद्यन्ते अचिरान्मोक्षं प्रपद्यन्ते अचिरान्मोक्षं प्रपद्यन्ते।